श्रीगुरुभ्यो नमः। इदानीं मीमांसा न्यायप्रकाशे आपदेवकृत मीमांसा न्यायप्रकाशे मङ्गलश्लोकं पठामः। अद्य गुरुब्रह्मा गुरुविष्णु गुरुर्देवो महेश्वरः गुरुस्साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानाम् हयग्रीवम् उपास्महे। अयञ्च मीमांसा न्यायप्रकाशाख्यः ग्रन्थः आपदेवकृतः। महर्षि जैमिनिना पूर्वमीमांसाशास्त्रं सूत्ररूपेण प्रणीतं। तस्य शास्त्रस्य प्रकरणग्रन्थः भवति अयं मीमांसा न्यायप्रकाशः। प्रथमं तत्र मङ्गलश्लोकं पठामः। यत्कृपालेशमात्रेण पुरुषार्थचतुष्टयं प्राप्यते तमहं वन्दे गोविन्दं भक्तवत्सलम्। अनन्तगुणसम्पन्नम् अनन्तभजनप्रियम् अनन्तरूपिणं वन्दे गुरुमानन्दरूपिणम् इति द्वौ श्लोकौ तत्र मङ्गलश्लोकौ वर्तेते। प्रथमश्लोकेन देवतावन्दनं करोति आपदेवः। अनन्तरं द्वितीयश्लोकेन स्वगुरोः वन्दनं करोति। यत्कृपालेशमात्रेण पुरुषार्थचतुष्टयं प्राप्यते। यस्य भगवतः कृपालेशमात्रेण किञ्चिदेव कृपा अस्ति चेत् तेनैव कृपया तया कृपया एव पुरुषार्थचतुष्टयं प्राप्यते। तादृशं भक्तवत्सलं भक्तेषु वात्सल्यं यस्य सः भक्तवत्सलः। तादृशं भक्तवत्सलं गोविन्दं गोविन्दनामानं भगवन्तं श्रीकृष्णम् इत्यर्थः। अहं न्यायप्रकाशे कर्ता आपदेवः वन्दे नमस्कारं करोमि इत्यर्थः। अत्र प्रथमश्लोकेन भगवतः वन्दनं कृतवान् ग्रन्थकारः। अनन्तरं द्वितीयश्लोकेन स्वगुरोः वन्दनं करोति। स्वगुरुः कथं तत्र भवति इति चेत् व्याख्यानं करोति। अनन्तगुणसम्पन्नम् अनन्तभजनप्रियम् अनन्तरूपिणम् आनन्दरूपिणं गुरुं वन्दे इति। अनन्तेति दया दाक्षिण्य विनयादि अनेकगुणविशिष्टम् इत्यर्थः। अनन्तभजनप्रियम् इत्यस्य अनन्तो भगवान् विष्णुः तत् भजने प्रीतिमन्तम् इत्यर्थः। अनन्तरूपिणम् इति अत्र रूपशब्दः रूप्यते बोध्यते अनेनेति व्युत्पत्त्या रूपशब्दः अत्र नामपरः। तथा च अस्य आपदेवस्य गुरोः नाम भवति आनन्तः इति आनन्ददेवः इति। तद् अनन्तभजनप्रियम् अनन्तो भगवान् विष्णुः तद्भजने प्रीतिमन्तम् इत्यर्थः। रूप्यते बोध्यते अनेनेति व्युत्पत्त्या रूपशब्दः नामपरः इति व्याख्यातम्। अनन्तनामानम् इत्यर्थः। अस्य गुरोः नाम भवति अनन्ताचार्यः इति। गुरोः परमात्मनः ऐक्यं स्मरति आनन्दशब्देन। तथा च अनन्तगुणसम्पन्नम् अनन्तभजनप्रियम् अनन्तरूपिणं वन्दे गुरुम् आनन्दरूपिणम् इति श्लोकद्वयेन यथा शास्त्रेषु आरम्भे तत्र अवश्यं मङ्गलं कर्तव्यं शिष्यशिक्षायै इति उक्तप्रकारेण मङ्गलद्वयं तत्र आचार्यवन्दनं देवतावन्दनम् इति वन्दनद्वयं तत्र ग्रन्थकारेण सम्यक् तत्र कृतमस्ति। अनन्तरं ग्रन्थारम्भे किञ्चित् पठामः। ಈಗ ಖಲು ಪರಮಕಾರುಣಿಕೇನ ಭಗವತಾ ಜೈಮಿನಿ ಋಷಿನಾ ಅಧಾತೋ ಧರ್ಮಜಿಜ್ಞಾಸಾ ಇತ್ಯಾದಿನ ದ್ವಾದಶಸು ಅಧ್ಯಾಯೇಷು ಧರ್ಮೋ ವಿಚಾರಿತಃ।
भगवान् जैमिनी ऋषिः तत्र पूर्वमीमांसाशास्त्रस्य प्रवर्तकः भवति। सः सूत्ररूपेण पूर्वमीमांसा शास्त्रं रचितवान्। तत्र प्रथमसूत्रं भवति अथातो धर्मजिज्ञासा इति। इत्यादिना 12 अध्यायेषु आहत्य 12 अध्यायाः सूत्ररूपेण एव भगवता जैमिनी ऋषिणा कृतमस्ति इति ज्ञायते। तत्र प्रथमसूत्रं भवति अथातो धर्मजिज्ञासा इति। अस्मिन् सूत्रे अथ अतः धर्मजिज्ञासा इति पदत्रयं विद्यते। अथ वेदाध्ययनानन्तरम् अतः वेदाध्ययनस्य कृतत्वादेव हेतोः धर्मजिज्ञासा धर्मविषयकविचारः कर्तव्यः इत्यर्थः। अत्र 12 अध्यायेषु धर्मः एव विचारितः भगवता जैमिनी ऋषिणा सूत्ररूपेण। तत्र वेदेन प्रयोजनमुद्दिश्य विधीयमानो अर्थो धर्मः इति लिख्यते ग्रन्थकारेण। धर्मस्य लक्षणं भवति। कः धर्मः इत्युक्ते वेदेन प्रयोजनमुद्दिश्य विधीयमानो अर्थः धर्मः। अर्थः इत्युक्ते कर्मशब्दस्य अत्र अर्थः इति मीमांसाशास्त्रकारैः उच्यते। तत् वेदेन प्रयोजनमुद्दिश्य विधीयमानो अर्थः। प्रयोजनम् अनुद्दिश्य न मन्दोपि प्रवर्तते इति न्यायेन किमपि प्रयोजनम् उद्दिश्य वेदेन इदं कुरु इदं मा कुरु इति यत् कर्तव्यतया अथवा न कर्तव्यतया विधीयते तदेव धर्मः। धर्मशब्देन तदेव उच्यते इत्यर्थः। तस्य उदाहरणं भवति यथा यागादिः। यागदान होम आदिशब्देन यागदान होमादिकं तत्र गृहीतव्यं भवति। यागादिः यागदानहोमादिः तत्र वेदेन प्रतिपादितमस्ति, प्रयोजनमपि अस्ति। अतः यागदानहोमादिकं धर्मो भवति इत्यर्थः। तत्र विधेयत्वं तत्र कथं प्रतीयते इति व्याख्यानं करोति। सहि यजेत स्वर्गकामः इत्यादि वाक्येन स्वर्गमुद्दिश्य विधीयते। तत्र वेदेषु विधिवाक्येषु वेदगतविधिवाक्येषु यजेत स्वर्गकामः इत्यादि विधिवाक्येषु यजेत स्वर्गकामः इत्यादि वाक्येन ज्योतिष्ठोमेन स्वर्गकामो यजेत अग्निहोत्रं जुहुयात् स्वर्गकामः सोमेन यजेत इत्यादि वाक्यानि तत्र विधिवाक्यानि बहवः सन्ति। तत्र यजेत इत्यत्र यजेत स्वर्गकामः इत्यादि वाक्येन स्वर्गमुद्दिश्य यागः कर्तव्यतया विधीयते। स्वर्गाख्यं तत्र प्रयोजनं फलं। पूर्वमेव उक्तं किल, किमपि प्रयोजनमुद्दिश्य विधीयमानो अर्थो धर्मः इति। तदेव अत्र विव्रियते। यजेत स्वर्गकामः इति वाक्येन स्वर्गाख्यफलम् उद्दिश्य तत्र यागरूपो धर्मः विधीयते इति। तत्र विधायकत्वम् अस्मिन् वाक्ये कुत्र वर्तते इति प्रश्ने जाते ग्रन्थकारः व्याख्यानं करोति। यजेत इत्यत्र अस्ति अंशद्वयं। तत्र यजेत स्वर्गकामः इति पूर्वं तत्र ग्रन्थकारैः तत्र उक्तं किल उदाहरणरूपेण। तत्र यजेत इत्यत्र अंशद्वयम् अस्ति। यजि धातुः प्रत्ययश्च। यजेत इत्यत्र यजि धातुः अस्ति, तत्प्रत्ययः अस्ति, तथा च अंशद्वयं। तत्र अंशद्वये अपि तत्र प्रत्यये अस्ति, तत्र प्रत्यये अपि अस्ति अंशद्वयं। तत्र यजि धातुः अस्ति इति पूर्वम् उक्तं किल, तस्यार्थः यागः भवति। त इति प्रत्ययस्य प्रत्यये अपि अंशद्वयमस्ति। किं तत् इत्युच्यते आख्यातत्वं लिङ्त्वं च। आख्यातत्वम् इति अंशः, लिङ्त्वम् इति अंशः च तत्र प्रत्यये अस्ति। कस्मिन् प्रत्यये? यजेत इत्यत्र यजिधातोः अनन्तरं विद्यमान तप्रत्यये इत्यर्थः। तत्र आख्यातत्वलिङ्त्वाभ्यां
किं प्रतीयते तत्र आख्यातत्वञ्च दशसु लकारेषु विद्यते पूर्वं यद् उक्तं किल आख्यातत्वं लिङ्त्वम् इति तत्र प्रत्यये अपि अस्ति अंशद्वयम् आख्यातत्वं लिङ्त्वम् इति आख्यातत्वञ्च दशसु लकारेषु विद्यते तत्र आख्यातत्वम् इति यद् उक्तं किल तद् आख्यातत्वं कुत्र विद्यते इति प्रश्ने जाते दशसु लकारेषु आख्यातत्वं विद्यते एव दश लकाराः लट् लिट् लुट् लिट् लेट् लोट् लङ् लुङ् लुङ् ऋङ् इति दश लकारेषु सामान्यतया तत्र आख्यातम् इति नाम भवति तत्र दशसु लकारेषु अपि तत्र आख्यातत्वं वर्तते यथा मनुष्येषु सर्वेषु अपि मनुष्यत्वं वर्तते एवं दश लकारेषु आख्यातत्वरूपो धर्मः अस्ति एव इत्यर्थः अनन्तरं लिङ्त्वम् इति अंशः अस्ति किल आख्यातत्वं लिङ्त्वम् इति अंशद्वयम् अस्ति इति अस्माभिः पूर्वमेव उक्तं किल तत्र लिङ्त्वं पुनः लिङ्त्वांशेन किम् उच्यते इति चेत् केवलं लिङ्त्वम् इति धर्मः लिङ् एव अस्ति लिङ् लकारे एव लिङ्त्वरूपधर्मः अस्ति इत्यर्थः तथा च आख्यातत्वलिङ्त्वाभ्यां किम् उच्यते इति चेत् भावना उच्यते भावना नाम भवितुः भवनानुकूल भावक व्यापार विशेषः इति ग्रन्थकारैरेव तत्र लक्षणम् उच्यते भावनायाः सा च द्विविधा भवति तत्र भवितुः भवनानुकूल भावक व्यापार विशेषः इति उक्तं किल तस्य अर्थः भवति भवितुः प्रयोजकस्य भवनानुकूलः भवितुः प्रयोजकस्य भवनानुकूलः प्रवृत्त्यनुकूलः भावकव्यापारविशेषः यः भवति सः भावना इत्यर्थः तथा च प्रयोजकनिष्ठव्यापारविशेषः इत्यर्थः सा च शाब्दीभावना भवितुः उत्पद्यमानस्य भवनानुकूलः उत्पत्त्यनुकूलः भावकव्यापारविशेषः प्रयोजकनिष्ठव्यापारविशेषः भावना इति भावनाशब्दस्य अर्थः भवति सा च भावना द्विविधा भवति शाब्दीभावना आर्थिभावना चेति तत्र पुरुषप्रवृत्त्यनुकूल भावकव्यापारविशेषः शाब्दीभावना इति शाब्दीभावनायाः लक्षणं ग्रन्थकारैः उच्यते पुरुषप्रवृत्त्यनुकूल भावकव्यापारविशेषः सा च लिङ्त्वांशेन उच्यते लिङ्त्वम् इति धर्मः अस्ति इति उक्तं किल तस्मिन् धर्मे शाब्दीभावना पुरुषप्रवृत्त्यनुकूलरूप शाब्दीभावना विद्यते इत्यर्थः सा च पुरुषप्रवृत्त्यनुकूल पुरुषस्य या प्रवृत्तिः भवति तत्प्रवृत्तिजनकव्यापारवान् अयम् इयं शाब्दीभावना इत्यर्थः सा च लिङ्त्वांशेन उच्यते कथं प्रतीयते इति चेत् लिङ् श्रवणे अयं मां प्रवर्तयति मत्प्रवृत्ति अनुकूल व्यापारवानयम् इति नियमेन प्रतीयमानत्वात् दशसु लकारेषु लिङ् लोट् तव्यप्रत्यय रूप त्रयो तत्र लकाराः विधायकप्रत्ययाः इति उच्यन्ते तथा च लिङ् श्रवणे लिङ् लकारश्रवणे शिष्यस्य किं ज्ञानं जायते अयम् आचार्यः मां किमपि कार्ये प्रेरयति इति जानाति तथा च लिङ् श्रवणे अयं मां प्रवर्तयति अयम् आचार्यः मां गवानयने प्रवर्तयति इति कथं जानाति गामानय इति लिङ् श्रवणेन तथा च किं ज्ञायते अनेन मत्प्रवृत्ति अनुकूल व्यापारवान् अयम् लिङ् शब्दः
मत्प्रवृत्ति अनुकूल व्यापारवानयं मम गवानयनरूप प्रवृत्तिः या विद्यते तस्य अनुकूल व्यापारवान् भवति अयं लिङ्शब्दः इति। तथा च नियमेन प्रतीयमानत्वात् यत्र यत्र प्रवृत्तिः तत्र तत्र लिङ्शब्दश्रवणत्वं लिङ्शब्दम् अथवा लोट् तव्यप्रत्ययं तथा च लिङ्श्रवणे सति प्रवृत्तिसत्वं लिङ्श्रवणाभावे प्रवृत्त्यभावः इति नियमः। स च प्रवृत्त्यनुकूलव्यापारविशेषः लोके पुरुषनिष्ठ अभिप्रायविशेषः। लोके तावत् लौकिकशब्दाः विद्यन्ते किल, तत्रापि यः कोऽपि पुरुषः अन्यं पुरुषं किमपि कार्ये तत्र प्रेरयति। तत्र विद्यमानः प्रेरणाख्यः शब्दः शाब्दीभावना इति वक्तुं न शक्यते, किन्तु पुरुषनिष्ठ अभिप्रायविशेषः तस्य पुरुषस्य यः अभिप्रायः भवति स एव तत्र अर्थः भवति। वेदे तु तादृशपुरुषाभावात् लिङ्गादिशब्दनिष्ठ एव। वेदस्तावत् शब्दरूपः, शब्दरूपे विद्यमाना या लिङ्क्तरूपधर्मः सा शब्दरूपत्वात् शब्दनिष्ठा भावना शाब्दीभावना इति उच्यते।